महीयसे धान्यं धनं वशं बहुपुत्रलाभं शतसंवत्सरं दीर्घायुः शतमानं भवति शतायुः पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति सह कुटुम्बयोः क्षेमस्थैर्यधैर्यवीर्य विजयाभयायुरारोग्य ऐश्वर्याभिवृद्धिरस्तु तथास्तु श्री अलर्मेल्मङ्गा पद्मावती नायका समेतस्य श्री श्रीनिवासस्वामिनः एवं शरन्नवरात्रोत्सवप्रयुक्ताख्य सप्तमदिवसे सायङ्काले सायमाराधनाङ्गं महालक्ष्मीदेव्याः परिपूर्णानुग्रहेण यजमानस्य सह कुटुम्बयोः यजमानस्य धर्मपत्न्याः सौभाग्याभिवृद्धिरस्तु तथास्तु संकल्पिता आलयस्य द्वितीयभागनिर्माणेन महालक्ष्मीदेव्याः परिपूर्णानुग्रहेण सकलविधवास्तु दोषशल्यदोष नरदोष नरदृष्टिदोष सकलविधदोषनिवारणोऽस्तु तथास्तु महालक्ष्मीदेव्याः परिपूर्णानुग्रहेण आलयस्य द्वितीयभागनिर्माणेन सकलकार्यदिग्विजय आनुकूल्यता फलसिद्धिरस्तु तथास्तु सत्याः सन्तु यजमानस्य कामाः रोचनो रोचमानः शोभनः शोभमानः कल्याणः शुभं शुभम्। जय बोल श्रीनिवास भगवान की, महालक्ष्मी माता की।